नमस्कारः। अद्य ज्योतिषगणितस्य ई-पाठ्यक्रमेऽस्मिन् भवतां शमेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। वस्तुतः अद्य यः खलु पाठः निर्धारितः वर्तते स वर्तते चतुर्थः पाठः पञ्चसिद्धान्ताः। यत् खलु पत्रं निर्धारितं वर्तते तद्वर्तते षोडशः पत्रं। ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। वस्तुतः पाठेऽस्मिन् वा अयं पाठः इतिहासादेव सम्बद्धोऽस्ति। अनेनैव प्रकारेण पाठस्यास्य कानिचित् उद्देश्यानि सन्ति। अर्थात् पाठस्यास्य अध्ययनेन को लाभः भविष्यति वा यः छात्रः पाठः पठिष्यति स तु किं कर्तुं समर्थः भविष्यति। अस्यापि ज्ञानं वा प्रयोजनं तु प्राथम्येन प्रतिपादनम् अस्यापि महत्त्वपूर्णस्थानं भजते। अतः पश्यन्तु तावत् किं वर्तते उद्देश्यं पाठस्यास्य। यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते यः खलु पाठः पठिष्यति स तु पञ्चसिद्धान्तानां ज्ञानी दक्षः भविष्यति। अर्थात् के च सन्ति पञ्चसिद्धान्ताः, कथं तेषाम् आविर्भावो भवत् इत्यादिकानां विविधप्रश्नानाम् उत्तरं दातुं समर्थः भविष्यति। अनेनैव प्रकारेण यत् खलु अपरम् उद्देश्यं वर्तते प्राचीनसिद्धान्तस्य नवीनसिद्धान्तस्य च ज्ञानं कर्तुं समर्थः भविष्यति। अनेनैव प्रकारेण प्राचीनब्रह्मादिसिद्धान्तानां वैशिष्ट्यज्ञाने कुशलो भविष्यति। एवञ्च नवीनपञ्चसिद्धान्तानां परिचयप्रतिपादने कुशलः भविष्यति। वस्तुतः यथा वयं जानीमः यत् वेदाङ्गकालानन्तरमेव सिद्धान्तानां विवेचनं प्राप्यते। शकाब्दात् अनुमानतः 500 वर्षपूर्वं सौरादि पञ्चसिद्धान्तानां बोधो सञ्जातः। सिद्धान्तकाले ज्योतिषशास्त्रं विषयान् अधिकृत्य 3 भागेषु व्याकृतमासीत्। सिद्धान्तः, संहिता, होरा च। सिद्धान्तेषु पञ्चसिद्धान्ताः सन्ति: सौर, पैतामह, वसिष्ठ, रोमक, पौलिशश्च। अनेन प्रकारेण पश्यन्तु तावत् आलेखेऽस्मिन् यत् सौरसिद्धान्तः, पैतामहसिद्धान्तः, वसिष्ठसिद्धान्तः, रोमकसिद्धान्तः, पौलिशः सिद्धान्तः। विद्वांसः एतेषां सिद्धान्तानां प्राचीनताम् एवं स्वीकुर्वन्ति। सिद्धान्तानां प्राचीनता पैतामहः, वसिष्ठः, सौरः, पौलिशः अनेनैव क्रमेण भवति। एतेषां सिद्धान्तानां संग्रहः आचार्यः वाराहमिहिरः स्वग्रन्थे पञ्चसिद्धान्तिकायां कृतवान्। तेषु स्वमतमपि प्रकटीकृतवान्। यथा पौलिशकृतस्फुटोऽसौ तस्यासन्नस्तु रोमकः प्रोक्तः अस्पष्टतरः सावित्रः परिशेषौ दूरविभ्रष्टौ पञ्चसिद्धान्तिकायाम् एव वर्तते। तात्पर्यमस्ति यत् पौलिशसिद्धान्तः स्पष्टोऽस्ति। रोमकस्य सिद्धान्तोऽपि पौलिशसिद्धान्त इव अस्पष्टः वर्तते। सूर्यसिद्धान्तः तयोरपेक्षया अस्पष्टतरः वर्तते। वसिष्ठस्य सिद्धान्तः, ब्रह्मणश्च सिद्धान्तः तेषाम् अपेक्षा अल्पम् अस्पष्टं वर्तते। सर्वमेव ज्ञातुं शक्यते यत् सिद्धान्तानाम् अस्पष्टता सर्वाधिक अस्फुटतम सिद्धान्तः सौरसिद्धान्तः। सूर्यात् उद्भूतात् अस्य नाम सूर्यसिद्धान्तो अभवत्। अस्पष्टसिद्धान्तौ रोमकसिद्धान्तः, अस्पष्टसिद्धान्तौ कौ वर्तते यत् रोमकसिद्धान्तः, पौलिशसिद्धान्तश्च। अल्पस्फुटसिद्धान्तौ वसिष्ठसिद्धान्तः, पैतामहसिद्धान्तः। वसिष्ठसिद्धान्तस्तु वसिष्ठेन प्रोक्तः सिद्धान्तः, पैतामहसिद्धान्तस्तु ब्रह्मणा प्रोक्तः सिद्धान्तः। ऐतिहासिकाः विद्वांसः पौलिशसिद्धान्तं, रोमकसिद्धान्तं च वैदेशिकं, ब्रह्मसिद्धान्तं, वासिष्ठसिद्धान्तं, सौरसिद्धान्तं च भारतीयम् उक्तवन्तः। वैदेशिकयात्रिणः लेखकस्य अलबेरुनी इति संज्ञकस्य मतानुसारेण पौलिशसिद्धान्तं सिकन्दरीयादेशस्य वासी पुलिसः लिखितवान्। रोमकसिद्धान्तस्य प्रतिपादनं श्रीसेनः कृतवान्। अस्य विवेचनं तत्र रोमन साम्राज्यस्य प्रजाम् अधिकृत्य अभवत्। सिद्धान्तानां परिचयः एवमपि कर्तुं शक्यते।
पश्यन्तु तावत् भारतीयसिद्धान्ताः के सन्ति? ब्रह्मसिद्धान्तः, वसिष्ठसिद्धान्तः, सौरसिद्धान्तश्च। एवञ्च पाश्चात्यसिद्धान्तः, पौलिससिद्धान्तः, रोमकसिद्धान्तः। अत्र पंचसिद्धान्तानां द्विविधं स्वरूपं प्राप्यते। केन प्रकारेण? तत्र पंचसिद्धान्तानां द्विविधं संकलनं प्राचीनं नवीनं च वर्तते। प्राचीनसिद्धान्तपञ्चकस्य संकलनम् आचार्यवाहराहमिहिरेण कृतमस्ति। नवीनसिद्धान्तपञ्चकानाम् अभिधानानि सन्ति सूर्यसिद्धान्तः, सोमसिद्धान्तः, वसिष्ठसिद्धान्तः, रोमकसिद्धान्तः, साकल्योक्तः ब्रह्मसिद्धान्तश्च। संक्षेपेण सिद्धान्तः आलेखेऽस्मिन् पश्यन्तु तावत् ब्रह्मसिद्धान्तः पैतामहसिद्धान्तः वा प्राचीनमतेन, वसिष्ठसिद्धान्तः, सौरसिद्धान्तः, अपरः पौलिशसिद्धान्तः, अपरः रोमकसिद्धान्तश्च। नवीनसिद्धान्ताः के सन्ति? यथा सूर्यसिद्धान्तः, तदनन्तरं सोमसिद्धान्तः, तदनन्तरं वसिष्ठसिद्धान्तः, तदनन्तरं रोमकसिद्धान्तः, तदनन्तरं साकल्योक्तसिद्धान्तः वा ब्रह्मसिद्धान्तश्च। तत्र प्राचीनसिद्धान्तानां परिचयः अत्र मया संक्षेपेण दीयते। यथा वाराहमिहिरेण संकलितानां प्राचीनसिद्धान्तानां परिचयः एवं प्राप्यते। प्रथमं तावत् पैतामहसिद्धान्तस्य वा ब्रह्मसिद्धान्तस्य सिद्धान्तसम्बन्धे व्याख्यानं मया क्रियते। वाराहमिहिरस्य पंचसिद्धान्तिका ग्रन्थे ब्रह्मसिद्धान्तस्य उल्लेखः अतिसंक्षेपेण प्राप्यते। अस्य परिचर्चा पंचश्लोकेषु वर्तते। तदनुसारं ब्रह्मसिद्धान्तस्य कालः वेदाङ्गज्योतिषस्य सन्निकटं वर्तते। अस्य वैशिष्ट्यमस्ति यत् नक्षत्रसाधनं घनिष्ठा नक्षत्रतः प्रारभ्यते। केचित् विद्वांसः कालगणनाप्रसङ्गे शकपदस्य प्रायोगेण ब्रह्मसिद्धान्तस्य सत्तां शककालाद् अनन्तरं स्वीकुर्वन्ति, किन्तु इदं समीचीनं नास्ति। आचार्यवाराहमिहिरः सर्वेषां सिद्धान्तानां गणनाप्रसङ्गे शककालं स्वीकृतवान्। शङ्करबालकृष्णदीक्षितमहाभागः प्रथमस्य आर्यभटस्य दशगीतिकाग्रन्थस्य मङ्गलाचरणम् आधारीकृत्य ब्रह्मसिद्धान्तस्य स्थितिं प्रथमम् आर्यभट्टात् पूर्वं स्वीकरोति। ब्रह्मगुप्तमहाभागः अपि एवं कथयति। एतयोः मतानुसारं ब्रह्मसिद्धान्तं स्वीकृत्य ग्रहगणितस्य प्रतिपादनं सञ्जातम्। अनेन प्रकारेण ब्रह्मसिद्धान्तविषये एवं वक्तुं शक्यते यत् ब्रह्मसिद्धान्तः पंचसिद्धान्तिका ग्रन्थे पंचश्लोकाः। अस्य प्रतिपाद्यविषयः ग्रहगणितम् अस्ति। अयं सिद्धान्तः वेदाङ्गज्योतिषस्य सन्निकटं वर्तते। अनेन प्रकारेण यः खलु अपरः सिद्धान्तः वर्तते स वर्तते वासिष्ठसिद्धान्तः। वर्णविषयानुसारं वसिष्ठसिद्धान्तोऽपि पैतामहसिद्धान्त इव प्राचीनोऽस्ति। वाराहमिहिरः पंचसिद्धान्तिका ग्रन्थे द्वितीयाध्याये 13 श्लोकेषु वासिष्ठसिद्धान्तं निबद्धवान्। अस्य सिद्धान्तस्य रीतिः अन्यसिद्धान्तेभ्यः भिन्ना वर्तते। प्राचीनत्वात् अस्मिन् सिद्धान्ते ब्रह्मसिद्धान्ते च विविधाः दोषाः समायाताः। तस्मात् वाराहमिहिरः ब्राह्मसिद्धान्तं वसिष्ठसिद्धान्तं च दूरविभ्रष्टौ अर्थात् दोषपूर्णौ उक्तवान्। वर्तमाने उपलब्धे वसिष्ठसिद्धान्ते ज्योतिषशास्त्रस्य मूलभूतविषयाणाम् उल्लेखो विद्यते। तत्र तिथिसाधनं, दिनमानानयनं, लग्नसाधनानि विवेचितानि सन्ति। तस्मिन् सिद्धान्ते सूर्यचन्द्रयोः वर्णनमस्ति। अन्यग्रहाणामपि परिचर्चा प्राप्यते वा अन्यग्रहाणां तत्र सूक्ष्मरूपेण चर्चा वर्तते वा नैव समावर्तते। संक्षेपेण वसिष्ठसिद्धान्तस्य वैशिष्ट्यम् अत्र मया प्रतिपाद्यते। पश्यन्तु तावत् आलेखेऽस्मिन् यत् वसिष्ठसिद्धान्तः प्रथमं तावत् पंचसिद्धान्तिका ग्रन्थे द्वितीयाध्याये 13 श्लोकाः सन्ति। एवञ्च ब्रह्मसिद्धान्त इव प्राचीनः वर्तते। अनेनैव प्रकारेण वसिष्ठसिद्धान्तस्य वर्णविषयाः के च सन्ति, यथा तिथिसाधनं, दिनमानानयनं, लग्नसाधनादिकं च। अनेन प्रकारेण अग्रिमे पंक्तौ सूर्यचन्द्रयोः विवेचनं, तदग्रे अन्यग्रहाणां विवेचनं न प्राप्यते। अस्मिन्नेव क्रमे
अग्रिमः यः खलु सिद्धान्तः वर्तते रोमकसिद्धान्तः। तत्र पञ्चसिद्धान्तिका ग्रन्थे पूर्वोक्तयोः सिद्धान्तयोः अपेक्षा रोमकसिद्धान्तः किञ्चित् विस्तरेण प्राप्यते। प्राप्तसाक्ष्यानुसारं रोमकसिद्धान्तः पैतामहसिद्धान्ततः वासिष्ठसिद्धान्तश्च पश्चाद्वर्ती वर्तते। अस्मिन् प्रसङ्गे विविधसिद्धान्तेषु प्रतिपादितवर्षमानं द्रष्टव्यमस्ति। पश्यन्तु तावत् यत् सिद्धान्तेषु प्रतिपादितवर्षमानं कीदृशं वर्तते। पैतामहसिद्धान्ते वर्षमानं 65 दिनानि एकविंशतिघटिकात्मकं 25 फलात्मकं वर्तते। पौलिससिद्धान्ते तु वर्षमानं 65 दिनानि 15 घटिकाः 30 फलानि भवन्ति। शौर्यसिद्धान्तेपि अनेनैव प्रकारेण वर्तते। एवञ्च रोमकसिद्धान्तेपि इत्थमेव प्रतिपादितं वर्तते। एतेषु रोमकसिद्धान्तस्य वर्षमानं सर्वाधिकं भिन्नं वर्तते। वेदाङ्गज्योतिषे वर्तमानं 66,300 दिनानि भवन्ति। सर्वे प्राचीनाः सिद्धान्ताः वर्षमानं तदनुरूपं कथयन्ति। रोमकसिद्धान्तः वर्षमानम् आधारीकृत्य तदपेक्षा नवीनं प्रतिभाति, तथापि शककालात् पूर्वं विद्यते। हिपार्कस दैवज्ञस्य चेत् हिपार्कस वैज्ञानिकस्य चेत् मतमवलोक्यते, तदा पाश्चात्यवैज्ञानिकेन हिपार्कसेन विवेचितं वर्षमानं रोमकसिद्धान्ते वर्णितेन वर्षमाने सह साम्यं बिभर्ति। हिपार्कस महोदयस्य कालः 50,100 ईस्वीयपूर्वः आसीत्। अत्र सूर्यचन्द्रयोः गणना प्राप्यते। अन्यग्रहाणां साधनविधिः युगपद्धतिश्च तत्र न विवेचितमस्ति। अस्मिन्नेव क्रमे पौलिससिद्धान्ते चेत् विचार्यते तदा पञ्चसिद्धान्तिका ग्रन्थे वाराहमिहिरः 3, 6, 7, 18 अध्यायेषु पौलिससिद्धान्तस्य वर्णनं कृतवान्। रोमकसिद्धान्त इव पौलिससिद्धान्ते अहर्गणानां साधनं प्राप्यते। उभयोः प्रायः साम्यः वर्तते। यथा रोमकसिद्धान्ते तथैव पौलिससिद्धान्तेपि सूर्यचन्द्रयोः उल्लेखः प्राप्यते। मङ्गलप्रभृतिग्रहाणां गत्यादिकम् अत्र न विवेचितमस्ति। उभयोः साम्यमेव वर्तते। तत्र साम्यं प्राथम्येन चेत् साम्यं विचार्यते, तदा रोमकसिद्धान्ते अहर्गणानां विवेचनं, पौलिससिद्धान्तेपि अहर्गणानां विवेचनं। द्वितीयं यत् खलु साम्यं वर्तते, तत्र रोमकसिद्धान्ते सूर्यचन्द्रयोः वर्णनम् अन्यग्रहाणां विवेचनं नास्ति, परञ्च पौलिससिद्धान्तेपि सूर्यचन्द्रयोः वर्णनं वर्तते, अन्यग्रहाणामपि विवेचनं नास्ति। पौलिससिद्धान्ते किञ्चित् वैशिष्ट्यमपि विद्यते। ते सन्ति वैशिष्ट्यानि, तानि सन्ति वैशिष्ट्यानि यत् प्रथमं तावत् ग्रहाणां वक्रत्वं, ग्रहाणां मार्गत्वं, ग्रहाणाम् उदयास्तादीनां विवेचनं। यत् खलु अपरम् उद्देश्यं वर्तते देशान्तरसाधनं, तदनन्तरं चरसाधनं, तदनन्तरं चराद दिनमानादीनाम् आनयनं तु अग्रिमे पंक्तौ विवेचितमस्ति। यथा रोमकसिद्धान्ते तथैव पौलिससिद्धान्तेपि युगपद्धति विवेचितं दृश्यते, किन्तु तिथीनां विवेचनं, क्षयाधिमासानां च विवेचनं दृष्ट्वा इदम् अनुमीयते यत् पौलिससिद्धान्ते युगपद्धति विवेचनं भवेत्। भट्टोत्पलस्य उद्धरणेन इदमपि ज्ञायते यत् मूलपौलिससिद्धान्तस्य संशोधित परिष्कृत पौलिससिद्धान्तोऽपि भवेत्। शङ्करबालकृष्णदीक्षितमहाभागः तत्र श्लोकम् आधारीकृत्य द्वयोः पौलिससिद्धान्तयोः सत्तां स्वीकरोति। पश्यन्तु तावत् श्लोकमस्ति यत् खखाष्टमुनिरामास्वि नेत्राष्टशररात्रिपाः मानां चतुर्युगेनैते परिवर्ताः प्रकीर्तिताः इति तु ज्योतिषशास्त्रे भारतीयज्योतिषे प्रतिपादितं वर्तते। अत्र एकस्मिन् महायुगे भभ्रमाणां संख्या 1, 5, 8, 2, 2, 3, 7, 8, 0, 0। रात्रिपाः 1, क्षर 5, 8, 8, नेत्र 2, अश्वि 2, राम 3, मुनि 7, 8, 8, ख 0, ख
दुःख शून्यम उक्तमस्ति। श्लोकोऽयं पंचसिद्धान्तिका ग्रंथे न दृश्यते, किंतु भट्टोत्पलेन उद्धृत श्लोकेन सह साम्यं वर्तते। तत्र भभ्रमाणां संख्या अपि सादृश्यं वर्तते। अनेन अपरपौलिस सिद्धान्तस्य सत्ता अनुमीयते प्रतीयते च। तदनन्तरं चेत् सूर्य सिद्धान्तस्य सम्बन्धे विचार्यते तदा आचार्य वाराहमिहिरः पंचसिद्धान्तिका ग्रंथे 9, 10, 16, 17 अध्यायेषु कृतवान्। अयं सिद्धान्तः अपर सिद्धान्तेषु विशिष्टं वर्तते। वाराहमिहिरः सूर्य सिद्धान्तं स्पष्टतरं कथयति। केन प्रकारेण? तत्र अस्पष्टतरः सावित्रः परिशेषौ दूरविभ्रष्टौ पंचसिद्धान्तिकायाम् उक्तं वर्तते। अर्थात् सूर्य सिद्धान्तः अधिकम् अस्पष्टं वर्तते। अन्य सिद्धान्तौ ब्रह्म सिद्धान्तः वसिष्ठ सिद्धान्तश्च अल्पशुद्धौ वर्तेते, इदमपि वक्तुं शक्यते। तत्र सूर्य सिद्धान्तः विस्तृतः। अस्य सूर्य सिद्धान्तस्य तत्र वर्णनं वर्तते, विस्तृतः वर्तते सूर्य सिद्धान्तः। सूर्य सिद्धान्तः सूक्ष्मः वर्तते, सूर्य सिद्धान्तः अस्पष्टतरः वर्तते। अस्य कारणं वर्तते। कानि च कारणानि सन्ति? यत् सूर्य सिद्धान्ते प्रतिपादितं वर्षमानाधिकमानम् अधिकं शुद्धं वर्तते। अर्थात् वर्षमानं कीदृशं वर्तते? 65,300, 15 घटिका, 31 विघटिका एवञ्च 30 विपलानि भवन्ति। सर्वेषां ग्रहाणां साधनं तेषां स्पष्टीकरणमपि वर्तते, तिथ्यादीनां साधनमपि वर्तते। ग्रहाणां गतिप्रसङ्गे तेषां मार्गत्व वक्रत्वादीनां विवेचनमपि वर्तते। तत्र ग्रहगणितादीनां निरूपणमपि वर्तते। सूर्यसिद्धान्तस्य सूक्ष्मत्वस्य कारणानि इदं सर्वं सर्वाधिक शुद्धरूपेण प्रतिपादितम् अस्ति। सूर्यसिद्धान्तस्य प्रतिपादक ग्रन्थस्य संस्करणं कीदृशं वर्तते? तत्र वर्तमाने पंचसिद्धान्तिका ग्रन्थस्य संस्करणानि एवं प्राप्यते। पश्यन्तु तावत्। प्रथमं संस्करणं तु जी थीबो महोदयेन सुधाकर द्विवेदी महाभागेन च सम्पादितं संस्करणम्। अन्यत् संस्करणं टी एस कुपन्ना शास्त्री महोदयेन सम्पादितं संस्करणम्। उभयसंस्करणयोः सूर्यसिद्धान्तस्य वैशिष्ट्यं प्रतिपादितम् अस्ति। तत्र नवीनपञ्चसिद्धान्ताः अस्मिन् प्रसङ्गे चेत् विचार्यते तदा कीदृशं स्वरूपं समायाति? उपर्युक्तसिद्धान्ताः प्राचीनपञ्चसिद्धान्ताः सन्ति, नवीनपञ्चसिद्धान्ताः एवं सन्ति। के च सन्ति ते नवीनपञ्चसिद्धान्ताः? यत्तु प्रथमः सिद्धान्तः वर्तते स वर्तते सूर्यसिद्धान्तः, अपरः सोमसिद्धान्तः, तदनन्तरं वसिष्ठसिद्धान्तः, तदनन्तरं रोमसिद्धान्तः, तदनन्तरं ब्रह्मसिद्धान्तः वा साकल्यसिद्धान्तश्च। एतेषु सूर्यसिद्धान्तः सर्वाधिकः प्रचलितः वर्तते। सर्वे सिद्धान्ताः आर्षसिद्धान्ताः सन्ति। एतेषां प्रोक्तारः श्रोतारश्च एवं सन्ति। नवीनपञ्चसिद्धान्तानां प्रोक्तारः ब्रह्मा, तदनन्तरं श्रोता नारदः, तदनन्तरं तेन प्रोक्तं चन्द्रः वा, तदनन्तरं शौनकः, तदनन्तरं वसिष्ठः, तदनन्तरं माण्डव्यः, तदनन्तरं सूर्यः, तदनन्तरं मयः श्रोता सूर्यसिद्धान्तस्य। अनेन प्रकारेण अस्योल्लेखः आचार्य कमलाकरभट्टः स्वग्रन्थे कृतवान्। ब्रह्मा प्राह नारदाय हिमगुर्यच्छौनकायामलं माण्डव्याय च वसिष्ठसंज्ञकमुनिः सूर्यो मया याहयत्। अत्र चतुः मूलस्रोतांसि उल्लिखितानि सन्ति। तात्पर्यमस्ति ब्रह्मा नारदाय, चन्द्रः शौनकाय, वसिष्ठः माण्डव्याय, सूर्यश्च मयाय सिद्धान्तान् प्रोक्तवान्। प्रोक्तारम् आधारीकृत्य सिद्धान्तानां संज्ञा अभवत्। सूर्यसिद्धान्तः सूर्यदेवः अस्य सिद्धान्तस्य व्याख्यानं मयाय प्रोक्तवान्। उक्तञ्च न मे तेजः सः कश्चित् आख्यातुं नास्ति मेक्षरः मत अंशः पुरुषोऽयं ते निःशेषं कथयिष्यति। सूर्यसिद्धान्ते 9वें श्लोके अस्य वर्णनं वर्तते। अर्थात् सूर्यस्य तेजः न कोऽपि सोढुं समर्थोऽस्ति। अतः सूर्यस्य अंशात् समुत्पन्नः
पुरुषः मया निःशेषं समग्र ज्योतिषशास्त्रं प्रोक्तवान्। अत्र उक्तं वर्तते, तत्र भगवान् सूर्येण स्वयमेव उक्तं यत् तोषितस्तपसा तेन प्रीतस्तस्मै वरार्थिने ग्रहाणां चरितं प्रदान मया य सविता स्वयं विदितस्ते मया भावस्तोषितस्तपसा ह्यहं दद्यां कालाश्रियं ज्ञानं ग्रहाणां चरितं महत्। तत्र ग्रन्थस्य विषये विद्वज्जनानां मतमपि वर्तते। तत्र अलबेरुनी संज्ञकः वैदेशिकः यात्री लिखति यत् प्राप्तः सूर्यसिद्धान्तग्रन्थः आचार्य लाटदेवेन कृतः परिष्कृतः वा वर्तते। अस्य कालः वाराहमिहिराचारात् पूर्वस्ति। वेबर संज्ञकः पाश्चात्य विद्वान् कथयति यत् मिस्रदेशस्य नृपः तालमयसः टालमी संज्ञको वा तत्र अल्मज्येष्ठ संज्ञक ग्रंथं प्रणीतवान् मिस्रदेशस्य राजा एवं मयः वर्तते। किंतु सामान्यतया विद्वांसः लाटदेवम् एव अस्य ग्रन्थस्य कर्ता परिष्कर्ता च स्वीकुर्वन्ति। सूर्यसिद्धान्ते 14 500 श्लोकाश्च प्राप्यन्ते। अस्मिन्नेव क्रमे चेत् सोमसिद्धान्ते वा सोमसिद्धान्तस्य सन्दर्भे यदा विचार्यते तदा अस्य उपदेष्टा सोमः, सोमाद एव सोमसिद्धान्तस्य प्रवृत्तिः अभवत्। शौनकाय ज्योतिष अस्य उपदेष्टा सोमः शौनकाय ज्योतिषं प्रोक्तवान्। अस्मिन् ग्रन्थे 10 अध्यायाः एवञ्च 35 श्लोकाः सन्ति। ग्रन्थोऽयं सूर्यसिद्धान्तस्य समकालिकोऽस्ति। तदनन्तरं यदा विचार्यते तदा वसिष्ठसिद्धान्तः। वसिष्ठेन माण्डव्याय प्रोक्तः अयं सिद्धान्तः अन्यसिद्धान्तेभ्यः किञ्चित् भिन्नं वर्तते। अस्य वैशिष्ट्यमपि वर्तते। केन प्रकारेण वसिष्ठसिद्धान्तस्य वैशिष्ट्यं कीदृशं वर्तते। कस्यापि ग्रहस्य भगणमानं नास्ति, कक्षामानेन भगणमानादीनाम् आनयनं कृतं वर्तते वसिष्ठसिद्धान्ते। विषयाणां प्रतिपादने विषयं विहाय विषयेन असम्बद्धस्य अन्यविषयाणामपि विवेचनं प्राप्यते। अनेनैव प्रकारेण यत्तु अग्रिमं वैशिष्ट्यं वर्तते तद्वर्तते उत्क्रमज्या वर्णनमपि वर्तते अस्मिन् ग्रन्थे। उत्क्रमज्यामानं तत्र नास्ति। मन्दोच्चपदस्य अर्थोऽपि अस्मिन्नेव ग्रन्थे प्रतिपादितं वर्तते। यत्र मन्दफलं शून्यं भवेत् तदेव मन्दोच्चं भवति। अत्र अस्पष्टतरा परिभाषा वर्तते। अस्य सिद्धान्तस्य भेदद्वयौ प्राप्यते। कौ वर्तते भेदौ? प्रथमं तावत् वसिष्ठसिद्धान्तः, अपरस्तावत् वृद्धवसिष्ठसिद्धान्तः। अपरः भेदः अपि प्राप्यते। यत् कौ वर्तते भेदौ? लघुवसिष्ठसिद्धान्तः, वसिष्ठसिद्धान्तश्च। अस्मिन्नेव प्रसंगे प्राप्तग्रन्थौ तु अपूर्णौ स्तः। अत्र रोमस् सिद्धान्तस्य सम्बन्धे किञ्चित् सौक्षम्येन विचार्यते। अस्य अपरनाम लोमस् सिद्धान्तः अपि वर्तते। अस्मिन् ग्रन्थे 11 अध्यायाः 74 श्लोकाः सन्ति। रोमस् सिद्धान्तः सूर्यसिद्धान्तेन सह साम्यं बिभर्ति। अनेन इदं ज्ञायते यत् अयं सिद्धान्तः सूर्यसिद्धान्तात् पश्चात् उद्भूतः। अस्मिन् ग्रन्थे दक्षिणभारतस्य नदीनाम् उल्लेखः प्राप्यते। विद्वज्जनैः इदम् अनुमीयते यत् इयं रचना दक्षिणभारतेन सह सम्बद्धोऽस्ति। अस्य सिद्धान्तस्य परिष्कारः श्रीसेनः कृतवान्। यथा अस्मिन् श्लोके प्राप्यते, लाटात् सूर्यशशाङ्कौ मध्यरविन्दुचन्द्रपातौ च कुजबुध शीघ्र बृहस्पति शीत शीघ्र शनैश्चरान् मध्यान् युगयात वर्षभगणान् वसिष्ठान् विजयनन्दी कृतपातान् मन्दोच्च परिधिपात स्पष्टीकरणाद्यार्यभट्टात् श्रीसेन गृहीत्वा रत्नोच्च रोमकः कृतः कन्था एतान्येव गृहीत्वा वसिष्ठो विष्णुश्चन्द्रेण। अनेन प्रकारेण भारतीय ज्योतिषे तु उक्तं वर्तते। अर्थात् श्रीसेनः लाटस्य ग्रन्थतः मध्यम सूर्यः, चन्द्रः, चन्द्रोच्चः, चन्द्रपातः, भौमः, बुध गुरु शुक्र शनैश्चरान् गृहीत्वा तत्र वसिष्ठसिद्धान्तात् युगानां गतमानं भगणान् विजयानन्दीकृत ग्रन्थतः पातान् आर्यभटात् मन्दोच्च परिधि पात स्पष्टीकरणानि गृहीत्वा रोमकं सिद्धान्तं परिष्कृतवान्।
एतैः एवं सिद्धान्तैः विष्णुचन्द्रः वसिष्ठसिद्धान्तं कृतवान्। एतत् सर्वं प्रकारान्तरेण एवमपि ज्ञातुं शक्यते यत् श्रीसेन कृतः रोमससिद्धान्तः लाट् ग्रन्थात् सूर्यादीनां मानं पश्यन्तु चक्रेऽस्मिन् यत् वसिष्ठसिद्धान्तात् युगानां गतमानं भगणादिकानां च विजयानन्दी ग्रन्थतः पातान् आर्यभट्टात् मन्दोच्च परिध्यादीनां तत्र ग्रहणं कृतं वर्तते। अत्र साकल्योक्तः ब्रह्मसिद्धान्तस्य विषये यदा विचार्यते यत् कीदृशं स्वरूपं वर्तते ग्रन्थस्यास्य, अस्य उपदेष्टा ब्रह्मा अस्ति, सः नारदाय ब्रह्मसिद्धान्तम् उपदिष्टवान्। अस्मिन् ग्रन्थे षडध्यायाः 64,700 श्लोकाश्च सन्ति। अस्य सिद्धान्तस्य वैशिष्ट्यं संक्षेपेण विषयस्य प्रतिपादनमस्ति। अस्मिन् ग्रन्थे धर्मशास्त्रीय विषयाणामपि विवेचनं वर्तते। एवं नवीनपञ्चसिद्धान्ताः संक्षेपेण सन्ति। आचार्यवाराहमिहिरस्य पंचसिद्धान्तिका ग्रन्थे सिद्धान्तानां वर्णितः तत्र उत्पत्तिक्रमः। वाराहमिहिरः पंचसिद्धान्तिकायां पंचसिद्धान्तानाम् उद्भवक्रमं सूर्यारुणसंवादे प्रस्तुतवान्। तेषां क्रमः एवं वर्तते यत् परात्पर विष्णुः तस्मात् ब्रह्मा सूर्यश्च, तत्र ब्रह्मणा वसिष्ठः, वसिष्ठात् पराशरः, पराशरात् पौलिशः, अस्मिन्नेव क्रमे पौलिशात् गर्गादयः आचार्याः भवन्ति। एवञ्च सूर्यात् मयः रोमकश्च। अनेन प्रकारेण ज्योतिषशास्त्रे पंचसिद्धान्ताः विवेचिताः सन्ति। पंचसिद्धान्तिकानां ज्ञानादेव ज्योतिषशास्त्रस्य मूलस्य ज्ञानं सारल्येन कर्तुं शक्यते। अनेन प्रकारेण पाठस्यास्य का वर्तते सारांशिका चेत् सारांशरूपेण पाठस्यास्य अध्ययनस्य चेत् विचिकित्सा वर्तते तर्हि किं भविष्यति? तदा वयं जानीमः यत् पंचसिद्धान्ताः ज्योतिषशास्त्रस्य स्तम्भाः सन्ति। एतेषां दर्शनं वेदाङ्गकालादनन्तरं भवति। पंचसिद्धान्तानां द्विधं स्वरूपं दृश्यते, प्राचीनपञ्चसिद्धान्ताः, नवीनपञ्चसिद्धान्ताश्च। प्राचीनसिद्धान्ताः शौर, पैतामह, वासिष्ठ, रोमक, पौलिशसंज्ञकाः सन्ति। येषां विवेचनम् आचार्यवाराहमिहिरः स्वग्रन्थे पंचसिद्धान्तिकायां कृतवान्। नवीनपञ्चसिद्धान्ते सूर्य, सोम, वसिष्ठ, रोमस, ब्रह्मसिद्धान्ताश्च प्राप्यन्ते। एतेषां सर्वेषां विषयाणां विवेचनम् अत्र कृतं वर्तते। अनेन प्रकारेण पंचसिद्धान्तिकायाः पाठस्यास्य अध्ययनेन सारल्येन ज्ञानं कर्तुं शक्यते। अनेन प्रकारेण मया सर्वम् उपदिष्टम्। अनेन प्रकारेण इव पाठस्यास्य परिपूर्तिर्भवति। इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।